जय माँ कुलदेवी। जब जब कुल में संकट आता है, जब पितृदोष, ग्रह दोष या दरिद्रता चारों ओर से घेर लेती है, तब कुल देवी का स्मरण ही रक्षा करता है। शास्त्रों में वर्णित यह कुलदेवी सर्वारिष्ट निवारण स्तोत्र विशेष रूप से संकटों का अंत करने वाला है। भक्ति भाव से इसका श्रवण करने पर कुल पितरों का आशीर्वाद प्राप्त होता है, घर परिवार में सुख शांति आती है और अदृश्य संकट भी दूर हो जाते हैं। आज पूर्ण श्रद्धा से यह स्तोत्र अवश्य सुने। श्री कुलदेवी सर्वारिष्ट निवारण स्तोत्रम्। सर्वारिष्टहरां देवीं कुलोत्पन्नां सुरेश्वरीं स्मृतिमात्रेण या नित्यं पापदोषं व्यपोहति। गृहक्लेशहरां नित्यां दारिद्र्यविनिवारिणीं सन्तानसुखदां देवीं प्रणतोऽस्मि जनार्दनीं। शत्रुसन्तापसंहारां रोगशोकभयापहां भक्तानुग्रहदां नित्यां नमामि जगतां श्रियं। कुलपितृप्रसादायै दोषसर्पविनाशिनीं वास्तुदोषहरां नित्यां प्रणमामि पुनः पुनः। मृत्युभीतिनिवारिण्यै आयुबलप्रदायिनीं कुलरक्षाकरां नित्यां नमामि भक्तवत्सलां। धनधान्यसमृद्ध्यर्थं सौभाग्यप्रददायिनीं सकलारिष्टसंहारां नमामि करुणामयीं। मङ्गलप्रदां शान्त्यर्थं कल्याणफलदायिनीं विघ्ननाशकरां नित्यां प्रणतोऽस्मि नमोऽस्तु ते। दुष्टग्रहप्रशमनीं कुलदोषविनाशिनीं सर्वारिष्टनिवारिण्यै नमः सिद्धिप्रदायिनी। यः पठेत् प्रातरुत्थाय भक्तिभावसमन्वितः तस्य सर्वारिष्टनाशः कुलदेव्याः प्रसादतः। सर्वारिष्टहरां देवीं कुलोत्पन्नां सुरेश्वरीं स्मृतिमात्रेण या नित्यं पापदोषं व्यपोहति। गृहक्लेशहरां नित्यां दारिद्र्यविनिवारिणीं सन्तानसुखदां देवीं प्रणतोऽस्मि जनार्दनीं। शत्रुसन्तापसंहारां रोगशोकभयापहां भक्तानुग्रहदां नित्यां नमामि जगतां श्रियं। कुलपितृप्रसादायै दोषसर्पविनाशिनीं वास्तुदोषहरां नित्यां प्रणमामि पुनः पुनः। मृत्युभीतिनिवारिण्यै आयुबलप्रदायिनीं कुलरक्षाकरां नित्यां नमामि भक्तवत्सलां। धनधान्यसमृद्ध्यर्थं सौभाग्यप्रददायिनीं सकलारिष्टसंहारां नमामि करुणामयीं। मङ्गलप्रदां शान्त्यर्थं कल्याणफलदायिनीं विघ्ननाशकरां नित्यां प्रणतोऽस्मि नमोऽस्तु ते। दुष्टग्रहप्रशमनीं कुलदोषविनाशिनीं सर्वारिष्टनिवारिण्यै नमः सिद्धिप्रदायिनी। यः पठेत् प्रातरुत्थाय भक्तिभावसमन्वितः तस्य सर्वारिष्टनाशः कुलदेव्याः प्रसादतः। सर्वारिष्टहरां देवीं कुलोत्पन्नां सुरेश्वरीं स्मृतिमात्रेण या नित्यं पापदोषं व्यपोहति। गृहक्लेशहरां नित्यां दारिद्र्यविनिवारिणीं सन्तानसुखदां देवीं प्रणतोऽस्मि जनार्दनीं। शत्रुसन्तापसंहारां रोगशोकभयापहां। भक्तानुग्रहदां नित्यां नमामि जगतां श्रियं। कुलपितृप्रसादायै दोषसर्पविनाशिनीं वास्तुदोषहरां नित्यां प्रणमामि पुनः पुनः। मृत्युभीतिनिवारिण्यै आयुबलप्रदायिनीं कुलरक्षाकरां नित्यां नमामि भक्तवत्सलां। धनधान्यसमृद्ध्यर्थं सौभाग्यप्रददायिनीं सकलारिष्टसंहारां नमामि करुणामयीं। मङ्गलप्रदां शान्त्यर्थं कल्याणफलदायिनीं विघ्ननाशकरां नित्यां प्रणतोऽस्मि नमोऽस्तु ते। दुष्टग्रहप्रशमनीं कुलदोषविनाशिनीं सर्वारिष्टनिवारिण्यै नमः सिद्धिप्रदायिनी। यः पठेत् प्रातरुत्थाय भक्तिभावसमन्वितः तस्य सर्वारिष्टनाशः कुलदेव्याः प्रसादतः। सर्वारिष्टहरां देवीं कुलोत्पन्नां सुरेश्वरीं स्मृतिमात्रेण या नित्यं पापदोषं व्यपोहति। गृहक्लेशहरां नित्यां दारिद्र्यविनिवारिणीं सन्तानसुखदां देवीं प्रणतोऽस्मि जनार्दनीं। शत्रुसन्तापसंहारां रोगशोकभयापहां भक्तानुग्रहदां नित्यां नमामि जगतां श्रियं। कुलपितृप्रसादायै दोषसर्पविनाशिनीं वास्तुदोषहरां नित्यां प्रणमामि पुनः पुनः। मृत्युभीतिनिवारिण्यै आयुबलप्रदायिनीं कुलरक्षाकरां नित्यां नमामि भक्तवत्सलां। धनधान्यसमृद्ध्यर्थं सौभाग्यप्रददायिनीं सकलारिष्टसंहारां नमामि करुणामयीं। मङ्गलप्रदां शान्त्यर्थं कल्याणफलदायिनीं विघ्ननाशकरां नित्यां प्रणतोऽस्मि नमोऽस्तु ते। दुष्टग्रहप्रशमनीं कुलदोषविनाशिनीं सर्वारिष्टनिवारिण्यै नमः सिद्धिप्रदायिनी। यः पठेत् प्रातरुत्थाय भक्तिभावसमन्वितः तस्य सर्वारिष्टनाशः कुलदेव्याः प्रसादतः। सर्वारिष्टहरां देवीं कुलोत्पन्नां सुरेश्वरीं स्मृतिमात्रेण या नित्यं पापदोषं व्यपोहति। गृहक्लेशहरां नित्यां दारिद्र्यविनिवारिणीं सन्तानसुखदां देवीं प्रणतोऽस्मि जनार्दनीं। शत्रुसन्तापसंहारां रोगशोकभयापहां भक्तानुग्रहदां नित्यां नमामि जगतां श्रियं। कुलपितृप्रसादायै दोषसर्पविनाशिनीं वास्तुदोषहरां नित्यां प्रणमामि पुनः पुनः। मृत्युभीतिनिवारिण्यै आयुबलप्रदायिनीं कुलरक्षाकरां नित्यां नमामि भक्तवत्सलां। धनधान्यसमृद्ध्यर्थं सौभाग्यप्रददायिनीं सकलारिष्टसंहारां नमामि करुणामयीं। मङ्गलप्रदां शान्त्यर्थं कल्याणफलदायिनीं विघ्ननाशकरां नित्यां प्रणतोऽस्मि नमोऽस्तु ते। दुष्टग्रहप्रशमनीं कुलदोषविनाशिनीं सर्वारिष्टनिवारिण्यै नमः सिद्धिप्रदायिनी। यः पठेत् प्रातरुत्थाय भक्तिभावसमन्वितः तस्य सर्वारिष्टनाशः कुलदेव्याः प्रसादतः। सर्वारिष्टहरां देवीं कुलोत्पन्नां सुरेश्वरीं स्मृतिमात्रेण या नित्यं पापदोषं व्यपोहति। गृहक्लेशहरां नित्यं दारिद्र्यविनिवारिणीं सन्तानसुखदां देवीं प्रणतोऽस्मि जनार्दनीं। शत्रुसन्तापसंहारां रोगशोकभयापहां भक्तानुग्रहदां नित्यां नमामि जगतां श्रियं। कुलपितृप्रसादायै दोषसर्पविनाशिनीं वास्तुदोषहरां नित्यां प्रणमामि पुनः पुनः। मृत्युभीतिनिवारिण्यै आयुबलप्रदायिनीं कुलरक्षाकरां नित्यां नमामि भक्तवत्सलां। धनधान्यसमृद्ध्यर्थं सौभाग्यप्रददायिनीं सकलारिष्टसंहारां नमामि करुणामयीं। मङ्गलप्रदां शान्त्यर्थं कल्याणफलदायिनीं विघ्ननाशकरां नित्यां प्रणतोऽस्मि नमोऽस्तु ते। दुष्टग्रहप्रशमनीं कुलदोषविनाशिनीं सर्वारिष्टनिवारिण्यै नमः सिद्धिप्रदायिनी। यः पठेत् प्रातरुत्थाय भक्तिभावसमन्वितः तस्य सर्वारिष्टनाशः कुलदेव्याः प्रसादतः। सर्वारिष्टहरां देवीं कुलोत्पन्नां सुरेश्वरीं स्मृतिमात्रेण या नित्यं पापदोषं व्यपोहति। गृहक्लेशहरां नित्यां दारिद्र्यविनिवारिणीं सन्तानसुखदां देवीं प्रणतोऽस्मि जनार्दनीं। शत्रुसन्तापसंहारां रोगशोकभयापहां भक्तानुग्रहदां नित्यां नमामि जगतां श्रियं। कुलपितृप्रसादायै दोषसर्पविनाशिनीं वास्तुदोषहरां नित्यां प्रणमामि पुनः पुनः। मृत्युभीतिनिवारिण्यै आयुबलप्रदायिनीं कुलरक्षाकरां नित्यां नमामि भक्तवत्सलां। धनधान्यसमृद्ध्यर्थं सौभाग्यप्रददायिनीं सकलारिष्टसंहारां नमामि करुणामयीं। मङ्गलप्रदां शान्त्यर्थं कल्याणफलदायिनीं विघ्ननाशकरां नित्यां प्रणतोऽस्मि नमोऽस्तु ते। दुष्टग्रहप्रशमनीं कुलदोषविनाशिनीं सर्वारिष्टनिवारिण्यै नमः सिद्धिप्रदायिनी। यः पठेत् प्रातरुत्थाय भक्तिभावसमन्वितः तस्य सर्वारिष्टनाशः कुलदेव्याः प्रसादतः। सर्वारिष्टहरां देवीं कुलोत्पन्नां सुरेश्वरीं स्मृतिमात्रेण या नित्यं पापदोषं व्यपोहति। गृहक्लेशहरां नित्यां दारिद्र्यविनिवारिणीं सन्तानसुखदां देवीं प्रणतोऽस्मि जनार्दनीं। शत्रुसन्तापसंहारां रोगशोकभयापहां भक्तानुग्रहदां नित्यां नमामि जगतां श्रियं। कुलपितृप्रसादायै दोषसर्पविनाशिनीं वास्तुदोषहरां नित्यां प्रणमामि पुनः पुनः। मृत्युभीतिनिवारिण्यै आयुबलप्रदायिनीं कुलरक्षाकरां नित्यां नमामि भक्तवत्सलां। धनधान्यसमृद्ध्यर्थं सौभाग्यप्रददायिनीं सकलारिष्टसंहारां नमामि करुणामयीं। मङ्गलप्रदां शान्त्यर्थं कल्याणफलदायिनीं विघ्ननाशकरां नित्यां प्रणतोऽस्मि नमोऽस्तु ते। दुष्टग्रहप्रशमनीं कुलदोषविनाशिनीं सर्वारिष्टनिवारिण्यै नमः सिद्धिप्रदायिनी। यः पठेत् प्रातरुत्थाय भक्तिभावसमन्वितः तस्य सर्वारिष्टनाशः कुलदेव्याः प्रसादतः। सर्वारिष्टहरां देवीं कुलोत्पन्नां सुरेश्वरीं स्मृतिमात्रेण या नित्यं पापदोषं व्यपोहति। गृहक्लेशहरां नित्यां दारिद्र्यविनिवारिणीं सन्तानसुखदां देवीं प्रणतोऽस्मि जनार्दनीं। शत्रुसन्तापसंहारां रोगशोकभयापहां भक्तानुग्रहदां नित्यां नमामि जगतां श्रियं। कुलपितृप्रसादायै दोषसर्पविनाशिनीं वास्तुदोषहरां नित्यां प्रणमामि पुनः पुनः। मृत्युभीतिनिवारिण्यै आयुबलप्रदायिनीं कुलरक्षाकरां नित्यां नमामि भक्तवत्सलां। धनधान्यसमृद्ध्यर्थं सौभाग्यप्रददायिनीं सकलारिष्टसंहारां नमामि करुणामयीं। मङ्गलप्रदां शान्त्यर्थं कल्याणफलदायिनीं विघ्ननाशकरां नित्यां प्रणतोऽस्मि नमोऽस्तु ते। दुष्टग्रहप्रशमनीं कुलदोषविनाशिनीं सर्वारिष्टनिवारिण्यै नमः सिद्धिप्रदायिनी। यः पठेत् प्रातरुत्थाय भक्तिभावसमन्वितः तस्य सर्वारिष्टनाशः कुलदेव्याः प्रसादतः। सर्वारिष्टहरां देवीं कुलोत्पन्नां सुरेश्वरीं स्मृतिमात्रेण या नित्यं पापदोषं व्यपोहति। गृहक्लेशहरां नित्यां दारिद्र्यविनिवारिणीं सन्तानसुखदां देवीं प्रणतोऽस्मि जनार्दनीं। शत्रुसन्तापसंहारां रोगशोकभयापहां भक्तानुग्रहदां नित्यां नमामि जगतां श्रियं। कुलपितृप्रसादायै दोषसर्पविनाशिनीं वास्तुदोषहरां नित्यां प्रणमामि पुनः पुनः। मृत्युभीतिनिवारिण्यै आयुबलप्रदायिनीं कुलरक्षाकरां नित्यां नमामि भक्तवत्सलां। धनधान्यसमृद्ध्यर्थं सौभाग्यप्रददायिनीं सकलारिष्टसंहारां नमामि करुणामयीं। मङ्गलप्रदां शान्त्यर्थं कल्याणफलदायिनीं विघ्ननाशकरां नित्यां प्रणतोऽस्मि नमोऽस्तु ते। दुष्टग्रहप्रशमनीं कुलदोषविनाशिनीं सर्वारिष्टनिवारिण्यै नमः सिद्धिप्रदायिनी। यः पठेत् प्रातरुत्थाय भक्तिभावसमन्वितः तस्य सर्वारिष्टनाशः कुलदेव्याः प्रसादतः। सर्वारिष्टहरां देवीं कुलोत्पन्नां सुरेश्वरीं स्मृतिमात्रेण या नित्यं पापदोषं व्यपोहति। गृहक्लेशहरां नित्यां दारिद्र्यविनिवारिणीं सन्तानसुखदां देवीं प्रणतोऽस्मि जनार्दनीं। शत्रुसन्तापसंहारां रोगशोकभयापहां भक्तानुग्रहदां नित्यां नमामि जगतां श्रियं। कुलपितृप्रसादायै दोषसर्पविनाशिनीं वास्तुदोषहरां नित्यां प्रणमामि पुनः पुनः। मृत्युभीतिनिवारिण्यै आयुबलप्रदायिनीं कुलरक्षाकरां नित्यां नमामि भक्तवत्सलां। धनधान्यसमृद्ध्यर्थं सौभाग्यप्रददायिनीं सकलारिष्टसंहारां नमामि करुणामयीं। मङ्गलप्रदां शान्त्यर्थं कल्याणफलदायिनीं विघ्ननाशकरां नित्यां प्रणतोऽस्मि नमोऽस्तु ते। दुष्टग्रहप्रशमनीं कुलदोषविनाशिनीं सर्वारिष्टनिवारिण्यै नमः सिद्धिप्रदायिनी। यः पठेत् प्रातरुत्थाय भक्तिभावसमन्वितः तस्य सर्वारिष्टनाशः कुलदेव्याः प्रसादतः। श्रीकुलदेवी सर्वारिष्टनिवारणस्तोत्रं श्रीकुलदेव्यार्पणमस्तु।